ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಶ್ರೀ ಶಿವದೇವರ ಮೌಳಿಯನ್ನು ಶ್ರೀ ಚಂದ್ರದೇವರು ಅಲಂಕರಿಸಿದ್ದಾರೆ. ಹಾಗಾಗಿ ಅವರಿಗೆ ಚಂದ್ರಮೌಳೀಶ ಅನ್ನುವ ಹೆಸರು ಬಂತು. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಚಂದ್ರಮೌಳೀಶ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಭಕ್ತಿಯಿಂದ ಶಿವದೇವರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಕೇಳುತ್ತಾರೋ ಅವರ ಜೀವನದ ಎಲ್ಲಾ ಸಮಸ್ಯೆಗಳು ಪಿತೃಪಕ್ಷ ಮುಗಿಯುವಷ್ಟರಲ್ಲಿ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಸರ್ವ ಭಯ ದೂರವಾಗುತ್ತದೆ. ಸುಖ ಶಾಂತಿ ನೆಮ್ಮದಿ ದೊರೆಯುತ್ತದೆ. ರೋಗ ನಾಶವಾಗುತ್ತದೆ. ಪಿತೃದೋಷ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಮತ್ತು ಪಿತೃಋಣ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ. ಭಯಾದೃಣಾದು ಪರತಂ ಮಂಸ್ಯಂತೆ ತ್ವಾಂ ಮಹಾರಥಾಃ ಯೇಷಾಂ ಚ ತ್ವಂ ಬಹುಮತೋ ಭೂತ್ವಾ ಯಾಸ್ಯಸಿ ಲಾಘವಂ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ. ನೀನು ಅಂಜಿ ರಣಭೂಮಿಯಿಂದ ಕಾಲ್ತೆಗೆದೆಯೆಂದು ಮಹಾರಥರೆಲ್ಲರೂ ನಿನ್ನನ್ನು ಹಳೆಯುವರು. ಇದುವರೆಗೆ ನೀನು ಯಾರಿಂದ ದೊಡ್ಡವನೆನಿಸಿಕೊಂಡಿರುವೆಯೋ ಇನ್ನು ಅವರಿಂದಲೇ ಕೀಳುತನವನ್ನು ಹೊಂದುವಿ ಎಂದು. ಇದನ್ನು ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಮಹಾನ್ ಯೋಧ ಶ್ರೀ ಅರ್ಜುನರಿಗೆ ಹೇಳುತ್ತಿದ್ದಾರೆ. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ "ಕಾಪಾಡಿ ಶಿವದೇವರೇ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ ಸರ್ವಾನಪಿ ಪುರುಷಾರ್ಥಾಂಸ್ತ್ವಮಹಂ ಪ್ರಣಮಾಮಿ ಚಂದ್ರಮೌಳೀಶಂ. ಯಚ್ಛಂತಿ ಯತ್ಪದಾಂಬುಜ ಭಕ್ತಾಃ ಕುತುಕಾತ್ ಸ್ವಭಕ್ತೇಭ್ಯಃ. सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः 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 सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः। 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 सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः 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 सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः। सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः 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 सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः। सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः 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 सर्वानपि पुरुषार्थांस्त्वमहं प्रणमामि चन्द्रमौळीशम्।